श्रीगणेशाय नमः। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कुलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्रह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्री ललिते रमे जय श्री विजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः
मरुतस्तु तवोच्छ्वास वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्रह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावती रमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाच्छ्रवणादस्य शत्रुभीतिरविनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभिन्नरः अथ श्रीसूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां
तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मालक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् स्त्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री कनकधारा स्तोत्रम् अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव
मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी
मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्रह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तुत उच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ
प्राणायामस्तव श्वासो रसना ते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्रीसूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यां
नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् स्त्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री कनकधारा स्तोत्रम् अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारिः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरो दर्शहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते
दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कुलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते
महालक्ष्म्यष्टकं स्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनम् द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्रह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तुत उच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्रह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च
तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः। श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाश्रवणादस्य शत्रुभीतिरविनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभिन्नरः। अथ श्रीसूक्त। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां। कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनाशः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा महालक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् स्त्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरो दर्शहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै
नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे कुलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी
जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्ट ऊः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्रह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तुत उच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच
स्तावकामे भविष्यन्ति श्रीयसो धर्मसम्भृताः विद्या विनय संपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाच्छ्रवणादस्य शत्रुभीतिरविनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्रीसूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा महालक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् स्त्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री कनकधारा स्तोत्रम्
अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्
दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषो लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। श्रीमहालक्ष्म्यार्पणमस्तु।